श्रृणुवत्स प्रवक्ष्यामि अद्यास्तोत्रं महाफलम् यः पठेत् सततं भक्त्या सैव विष्णुवल्लभः मृत्युव्याधि भयंकस्य नास्ति किंचित् कलौयुगे अपुत्रालभते पुत्रं त्रिपक्षं श्रवणं यदि द्वौ मासौ बन्धनं मुक्तिर्विप्रक्रात् श्रुतं यदि मृतवत्सा जीववत्सा षण्मासं श्रवणं यदि नौकायं संकटे युद्धे पठनाज्जयमाप्नुवात् लिखित्वा स्थापयद् गेहे नाग्निचौरभयं क्वचित् राजस्थाने जयी नित्यं प्रसन्नः सर्वदेवता। ॐ ह्रीं ब्रह्माणि ब्रह्मलोके च वैकुण्ठे सर्वमङ्गला इन्द्राणी अमरवत्यामम्बिका वरुणालये जमालये कालरूपा कुबेरभवने शुभा महानन्दाग्निकोणे च वायव्यां मृगवाहिनी नैऋत्यं रक्तदन्ता च ऐशान्यां शूलधारिणी पाताले वैष्णवीरूपा सिंहले देवमोहिनी सुरसा च मणिदीपे लंकायं भद्रकालिका रामेश्वरी सेतुवन्धे विमला पुरुषोत्तमे विरजा उग्रदेशे च कामाख्या नीलपर्वते कालिका वंगदेशे च अयोध्यायं महेश्वरी वरणस्यावन्नपूर्णा गयाक्षेत्रे गयेश्वरी कुरुक्षेत्रे भद्रकाली व्रजे कात्यायनी परा द्वारकायं महामायं मथुरायं महेश्वरी क्षुधात्वं सर्वभूतानं वेलात्वं सगरस्य च नवमी शुक्लपक्षस्य कृष्णस्यैकादशी परा दक्षस्य दुहिता देवी दक्षजग्गविनाशिनी रामस्य जानकी त्वं हि रावणध्वंसकारिणी चण्डमुण्डमधे देवी रक्तबीजविनाशिनी निशुम्भ शुम्भमथनी मधुकैटभघातिनी विष्णुभक्तिप्रदा दुर्गा सुखदा मोक्षदा सदा जया मे जागृतः पातु विजया पातु पृष्ठतः नारायणी शीर्षदेशे सर्वाङ्गसिंहवाहिनी शिवदूती उग्रचण्डा प्रत्यक्षे परमेश्वरी विशालाक्षी महामाया कौमारी शङ्खिनी शिवा चक्रिणी जगदात्री चरणवत्तारणप्रिया दुर्गा जयन्ती काली च भद्रकाली महोदरी नरसिंहे च वराही सिद्धिदात्री सुखप्रदा भयंकरी महारौद्री महाभयविनाशिनी। इति ब्रह्मयामले ब्रह्मनारदसंवादे आद्यास्तोत्रं समाप्तम्।